स्वागतम् अत्र भवतां समेषाम् ई-संस्कृतपाठशालायाम्। अहमस्मि ललितकुमारत्रिपाठी, राष्ट्रीयसंस्कृतसंस्थानस्य इलाहाबादस्थिते गङ्गानाथझा-परिसरे व्याकरणविभागे आचार्यः। अद्य वयम् अस्मिन् पाठे तृतीया विभक्ति, चतुर्थी विभक्तिं च पठिष्यामः। अस्माभिः पूर्वपाठेषु द्वितीया विभक्तिः, प्रथमा विभक्तिश्च पठिता। अस्मिन् पाठे प्रधानानि पाठ्यांशतत्त्वानि इमानि वर्तन्ते। तृतीया विभक्तौ तावत् कर्तृसंज्ञाविधायकं सूत्रं स्वतन्त्रः कर्ता, करणसंज्ञाविधायकं सूत्रं तावत् साधकतमं करणम्, अपि च अनयोः तृतीयाविधायकं सूत्रं तावत् कर्तृकरणयोः तृतीया इति सूत्राणि अधीत्य अस्माभिः तृतीयाविधायकानि अन्यानि अपि सूत्राणि अध्येष्यन्ते। यथा अपवर्गे तृतीया, सहयुक्ते अप्रधाने, इत्थंभूतलक्षणे, संज्ञोनितरस्यां कर्मणि, हेतौ। एतानि सूत्राणि अधीत्य अस्माभिः अस्मिन्नेव क्रमे हेतुकरणयोः मध्ये भेदोऽपि ज्ञास्यते। तृतीया विभक्तिं पठित्वा अस्माभिः अस्मिन्नेव पाठे चतुर्थी विभक्तेः अपि परिचयः प्राप्स्यते। सम्प्रति वयं तृतीया विभक्तिं पठामः। तृतीया विभक्तिः कारकतृतीया, कारकेतरतृतीया भेदेन द्विधा ज्ञातुं शक्यते। कारकतृतीया तावत् कर्तृतृतीया अथ च करणे तृतीया, कर्मणि तृतीया इति भेदेन विविधा वर्तते। कर्तृतृतीया यथा रामेण रावणः हतः, अत्र रामेण इत्यत्र कर्तृतृतीया वर्तते। करणे तृतीया यथा रामः बाणेन बालिनं हतवान्, अत्र बाणेन इत्यत्र करणे तृतीया वर्तते। कर्मणि तृतीया यथा मात्रा संजानीते, अत्र मात्रा संज्ञानस्य कर्म वर्तते, अतः मात्रा इत्यत्र कर्मणि तृतीया वर्तते। सम्प्रति वयं कर्तृसंज्ञाविधायकं, करणसंज्ञाविधायकं च पाणिनीयं सूत्रं पठामः। तत्र कर्तृसंज्ञाविधायकं सूत्रं वर्तते स्वतन्त्रः कर्ता। क्रियायां स्वातन्त्र्येण विवक्षितोऽर्थः कर्ता स्यात् इति वृत्तिः। क्रियायाः जनने यः स्वातन्त्र्येण विवक्षितः सः कर्तृसंज्ञः भवति। स्वातन्त्र्यं धात्वर्थव्यापाराश्रयत्वम्। उक्तं च वाक्यपदीये धातुनोक्तक्रिये नित्यं कारके कर्तृतेष्यते, विवक्षातः कारकाणि भवन्ति इति व्याकरणसिद्धान्तः। धातुना यदि यः व्यापारः विवक्षितः भवति तदा तद्व्यापाराश्रयः कर्ता भवति। अतएव स्थाली पचति, अग्निः पचति इत्यादयोऽपि प्रयोगाः भवन्ति। देवदत्तः पचति इत्यत्र पचधातुना देवदत्तस्य व्यापारः विवक्षितः, अतः अत्र देवदत्तः कर्ता। स्थाली पचति इत्यत्र तु पचधातुना स्थाल्याः व्यापारः विवक्षितः, अतः स्थाल्याः कर्तृत्वं, कारकत्वं तद्व्याप्य कर्तृत्वादिकं च वस्तुविशेषे विशेषणविशेष्यभाववद् न नियतं, किन्तु विवक्षाधीनं। यथा गौः सर्वं प्रति गौः एव, न तु कञ्चित् प्रति अगौः, न तथा कारकाणि। अत्र एतत् अवधेयं यत् कारकं तावत् वाक्यस्थक्रियां प्रति विचार्यते। वक्ता यदा यद्वस्तु येन रूपेण वक्तुम् इच्छति तत् कारकं भवति। अतः व्याकरणे विचारणीयं यत् कारकं वर्तते तत् वाक्यस्थपदेन बोधितं कारकं भवति। इत्थं च कारकाणां व्यवस्था कथं स्यादिति चेत् उच्यते प्रकृतधातुपात्तव्यापाराश्रयतया यः अर्थः विवक्षितः सः कर्ता भवति। व्यापारव्यधिकरणफलाश्रयः कर्म भवति। कर्तृकर्मद्वारकसम्बन्धेन व्यापारस्य फलस्य वा आश्रयः अधिकरणं भवति। इत्थं च पचधातुना यदा तण्डुलपाकाय कस्यचित् जनस्य अपेक्षिता क्रिया विवक्षिता, यथा अधिश्रयण, तण्डुलावपन, एधोपकर्षणादयः, तदा देवदत्तादिकः कश्चन जनः कर्ता भवति। यदा पचधातोः ज्वलनार्थः विवक्षितः तदा
एधाः कर्तारः। यदा पच धातोः तण्डुलधारणम् अर्थः तदा स्थालीकर्त्री इत्थं च विवक्षाधीना कारकव्यवस्था इति अस्माभिः अवधेयम्। सम्प्रति वयं करणसंज्ञाविधायकं सूत्रं पठामः। साधकतमं करणम् इत्यस्ति करणसंज्ञाविधायकं सूत्रम्। क्रियासिद्धौ प्रकृष्टोपकारकं कारकं करणसंज्ञं स्यात् इति तस्य अर्थः। क्रियासिद्धौ अर्थात् क्रियोत्पत्तौ यत् सहायभूतं तत् उपकारकम् अर्थात् साधकम् उच्यते। अतिशयितं साधकं साधकतमं भवति। साधकशब्दात् अतिशायने तमप् इत्यनेन तमप् प्रत्यये कृते साधकतमम् इति शब्दः व्युत्पद्यते। अत्र तमप् प्रत्ययेन प्रकर्षः आयाति। यद् व्यापारानन्तरं क्रियानिष्पत्तिः तत् प्रकृष्टम्। इत्थं च कर्तृव्यापाराधीन यद् व्यापाराव्यवहिता क्रियानिष्पत्तिः तत् तस्यां क्रियां करणम्। सूत्रे तमग्रहणं किमर्थम् इति जिज्ञासायां भट्टोजीदीक्षितेन उक्तं गंगायां घोषः। अस्य अयं भावः। सूत्रे साधकं करणम् इत्येव उच्यताम्। कारकाधिकारादेव साधकरूपस्य अर्थस्य लाभात् पुनः साधकग्रहणं प्रकृष्टं साधकम् इत्यर्थस्य बोधकं भविष्यति। तमग्रहणं किम् इति प्रश्नः वर्तते। तस्येदं समाधानं विहितं यत् कारकप्रकरणे गौणमुख्यन्यायः एतत् सूत्राद् अन्यत्र न प्रवर्तते। अन्यथा आधारोऽधिकरणम् इत्यत्र अन्वर्थमहासंज्ञाबलादेव आधारलाभे पुनः तद्ग्रहणसामर्थ्यात् सर्वावयवव्याप्त्या यः आधारः स एव अधिकरणसंज्ञः इत्येवम् अर्थः स्यात्। तथा सति तिलेषु तैलं दध्नि सर्पिः इत्यादौ एव स्यात्। गंगायां घोषः कूपे गरकुलम् इत्यादौ च न स्यात्। अतः अस्मिन् सूत्रे आधारग्रहणं कृतम्। सम्प्रति कर्तृकरणयोः तृतीया विधायकं सूत्रं पठामः। कर्तृकरणयोस्तृतीया अनभिहिते कर्तरि करणे च तृतीया स्यात्। रामेण बाणेन हतो बाली इति उदाहरणम्। अनुक्ते कर्तरि कर्मणि च अर्थे तृतीया विभक्तिः भवति। यथा रामेण बाणेन हतः बाली। अत्र रामः कर्ता बाणः करणम् उभयत्र तृतीया। हतः इत्यत्र कर्मणि तप्रत्ययः अतः तप्रत्ययेन कर्म उक्तम्। अन्यानि कारकाणि अनुक्तानि। कर्ता अपि अनुक्तः करणम् अपि अनुक्तम्। अतः अनुक्ते कर्तरि अनुक्ते च करणे तृतीया विभक्तिः अस्ति। अत्र इदम् एकं वार्तिकं पठितं प्रकृत्यादिभ्यो उपसंख्यानम्। अस्य उदाहरणानि प्रकृत्या चारुः प्रायेण याज्ञिकः गोत्रेण गार्ग्यः समेनैति विषमेणैति द्विद्रोणेन धान्यं क्रीणाति सुखेन दुःखेन वा याति इत्यादि। प्रकृत्यादिगणे पठितेभ्यः शब्देभ्यः तृतीया विभक्तिः भवति इति वर्तते वार्तिकस्य अर्थः। प्रकृति प्रायगोत्रादयः शब्दाः प्रकृत्यादिगणे पठिताः वर्तन्ते। अतः तेभ्यः तृतीया विभक्तिः भवति। यथा प्रकृत्या चारुः अत्र सम्बन्धः तृतीयार्थः। प्रकृतिः स्वभावः तत्सम्बन्धी चारुत्वान् इत्यर्थः। प्रायेण याज्ञिकः प्रायशब्दो बहुलवाची बहुलाचार संबंधी याज्ञिकत्वान् इत्यर्थः। गोत्रेण गार्ग्यः गोत्रम् अस्य गार्ग्यः इत्यर्थः। अत्र प्रथमा प्राप्ता समेन एति विषमेण एति। अत्र क्रियाविशेषणानां कर्मतया द्वितीया प्राप्ता। अनेन वार्तिकेन समेन एति विषमेण एति इति तृतीया विधीयते। द्विद्रोणेन धान्यं क्रीणाति द्विद्रोण संबंधी धान्यम इत्यर्थे षष्ठी प्राप्ता। सुखेन दुःखेन वा याति क्रियाविशेषणमेतत् क्रियाविशेषणत्वात् द्वितीया प्राप्ता। सम्प्रति वयं कर्मसंज्ञा करणसंज्ञा इति उभयसंज्ञा विधायकं सूत्रं पठामः। सूत्रमस्ति दिवः कर्म च। दिवः साधकतमं कारकं कर्मसंज्ञं स्यात् चात् करणसंज्ञम्। अक्षैः अक्षान् वा दीव्यति इति उदाहरणं भट्टोजीदीक्षितेन वैयाकरणसिद्धान्तकौमुद्यां प्रदत्तम्। दिवधात्वर्थं प्रति साधकतमस्य कर्मसंज्ञा करणसंज्ञा च भवति। अत्र चकारात् संज्ञाद्वयस्यापि समावेशः वर्तते न तु पर्यायेण संज्ञा। अक्षैः अक्षान् वा दीव्यति इति अत्र उदाहरणं
मूले दत्तम्। अत्र संज्ञाद्वयस्य फलं व्याख्यायता श्रीमता भट्टोजीदीक्षितेन प्रतिपादितं यत् मनसादेव इति कृदन्ते शब्दे मनस इत्यस्य कर्मसंज्ञया मनसा इति कर्मणि उपपदे दिवधातोः कर्मण्यण् इति सूत्रेण अण् प्रत्ययः भवति। मनस इत्यस्य करणसंज्ञापि वर्तते, अतः करणत्वात् अत्र तृतीया विभक्तिश्च सिद्ध्यति। उपपदसमासे मनसः संज्ञायाम् इत्यनेन तृतीयायाः अलुगि मनसादेवः इति प्रयोगः सम्पद्यते। यद्यपि अत्र कर्मसंज्ञा करणसंज्ञे स्तः, तथापि अत्र परत्वात् करणसंज्ञा प्रयुक्त्या तृतीया भवति। सम्प्रति एतद् विचारणीयं यत् यथा मनसादेवः इत्यत्र परत्वात् करणे तृतीया भवति, तथैव अक्षैः अक्षान्वा दीव्यति इत्यत्र केवलं तृतीया एव स्यात्, द्वितीया कथं प्रदर्श्यते? अत्रापि कर्मकरणसंज्ञयोः समावेशे सत्यपि परत्वात् करणे तृतीया एव स्यात्। अस्याः शङ्कायाः समाधानं श्रीमता भट्टोजीदीक्षितेन कार्यकालपक्षम् आश्रित्य एवं विहितं यत् कार्यकालपक्षे कर्मणि द्वितीया इति सूत्रस्थले यदा एतस्य सूत्रस्य उपस्थापनं भवति तदा अनेन सूत्रेण अत्र दिवधातोः साधकतमस्य कारकसंज्ञा कर्मसंज्ञा च क्रियते। कर्मसंज्ञा तत्र निष्फला भवति, अतः तत्साफल्याय द्वितीया भवति, अतः द्वितीयान्तप्रयोगः साधुः। किञ्च नागेशभट्टस्तु एवं प्रतिपादयति यद् अक्षाणां दिवधातोः साधकतमत्वविवक्षायाम् उभयसंज्ञासमावेशे परत्वात् तृतीयैव। अक्षाणां यदा फलाश्रयत्वेन विवक्षा तदा कर्तुरिच्छित्वं कर्म इत्यनेन कर्मत्वात् कर्मणि द्वितीया, अतः द्वितीयान्तः प्रयोगः साधुः। साधकतमत्वेन विवक्षिते संज्ञाद्वयस्य समावेशस्थले तु तृतीयैव इति नागेशभट्टस्य आशयः। अस्माभिः कर्तरिकरणे च तृतीया अधीता। सम्प्रति वयं कर्तरिकरणभिन्ने अर्थे तृतीयां पठिष्यामः। अपवर्गे तृतीया। अपवर्गः फलप्राप्तिः, तस्यां द्योत्यायां कालाध्वनोः अत्यन्तसंयोगे तृतीया स्यात्। आहना क्लोशेन वा अनुवाको अधीतः। अपवर्गे किं मासम् अधीतो नायातः। गुणक्रियाद्रव्यैः सह कालाध्वनोः निरन्तरसंयोगे कालाध्वनोः अत्यन्तसंयोगे इति सूत्रेण द्वितीया विभक्तिः अस्माभिः अधीता। किञ्च यदा वाक्येन फलप्राप्तिरूपः अर्थः प्रकटनीयः भवति तदा गुणक्रियाद्रव्यैः सह कालाध्वनोः निरन्तरसंयोगे कालवाचकात् अध्ववाचकात् शब्दाच्च तृतीया विभक्तिः भवति। यथा अहना अनुवाकः अधीतः, क्रोशेन अनुवाकः अधीतः। अत्र अहना इति तृतीयान्तेन एतद् ज्ञायते यद् अध्ययनस्य फलं यद् अनुवाकज्ञानं तदपि तेन गृहीतं। द्वितीयान्तप्रयोगेण तु फलप्राप्तिविषये न किञ्चित् प्रतीयते। अपवर्गे किं मासम् अधीतो नायातः। यदि फलप्राप्तिरूपः अर्थः विवक्षितः न भवति तदा तृतीया नैव विधीयते इत्यस्ति तात्पर्यम्। सह युक्ते अप्रधाने सहार्थेन युक्ते अप्रधाने तृतीया स्यात्। पुत्रेण सहागतः पिता। एवं साकं सार्धं समं योगेपि विनापि तद्योगं तृतीया वृद्धो यूना इत्यादि निर्देशात्। सहार्थक शब्दानां प्रयोगे यः अप्रधानः तस्मात् तृतीया विभक्तिः भवति इति सूत्रस्य आशयः। पुत्रेण सहागतः पिता युक्तग्रहणेन अत्र सहार्थः लभ्यते, येन साकं सार्धं समम् इत्यादि शब्दानां प्रयोगेपि अप्रधानात् तृतीया विभक्तिः भवति। वृद्धो यूना इति निर्देशात् सहार्थक शब्दस्य अप्रयोगेपि सहार्थे द्योत्ये तृतीया विभक्तिः भवति। पितुः आगमनक्रियया सम्बन्धः शाब्दः वर्तते, पुत्रस्य तु आगमनक्रियया सम्बन्धः साहित्यगम्यः वर्तते, अतः आर्थः वर्तते। अतः पितुः प्राधान्यं पुत्रस्य च अप्राधान्यं वर्तते। यद्यपि पुत्रस्यापि आगमनक्रियायाः अनुक्तकर्तृत्वात् अनुक्ते कर्तरि इत्यनेन तृतीया सिद्धा, तथापि पुत्रेण सह स्थूलः इत्याद्यर्थं सूत्रम् आवश्यकम् इति अवधेयम्। येनाङ्गविकारः येनाङ्गेन विकृतेन अङ्गिनो विकारो लक्ष्यते ततः तृतीया स्यात्। अक्षणाकाणः अक्षिसम्बन्धिकाणत्वविशिष्टः इत्यर्थः। अङ्गविकारः किम् अक्षिकाणमस्य। अत्र अङ्गशब्दः अर्ष आद्यजन्तः। अङ्गानि सन्ति अस्य इति अङ्गम् इति विग्रहेण अत्र अङ्गं शरीरम्। अङ्गस्य शरीरस्य विकारः अङ्गविकारः।
शरीरविकारः इत्यर्थः। येन शरीरविकारः ज्ञायते तद्वाचकात् तृतीया इति लभ्यते। येन इति सर्वनाम्ना अर्ष आद्यजन्त अंगशब्दस्य प्रकृतिभूतः अवयवः परामृश्यते। तथा च येन अवयवेन इत्यर्थः लभ्यते। न हि अविकृतेन अंगेन अंगिनो विकारः संभवति, अतः येन विकृतेन अंगेन इत्यर्थः आयाति। अतः उक्तार्थः प्रतिफलति येन विकृतेन अंगेन अंगिनः विकारः लक्ष्यते, तस्मात् विकृतांगवाचकात् तृतीया विभक्तिः भवति। यथा अक्षणाकाणः, काणः शब्दः काणत्ववति वर्तते, संबंधः तृतीयार्थः, सच काणत्वे अन्वेति। अत्र संबंधः विकार प्रयुक्तत्व रूपः, अतः अक्षि विकार प्रयुक्त काणत्ववान् इत्यर्थः टीकासु निरूपितः। इत्थं भूतलक्षणे कंचित् प्रकारं प्राप्तस्य लक्षणे तृतीया स्यात् जटाभिस्तापसः, जटाज्ञाप्य तापसत्व विशिष्टः इत्यर्थः। अयं प्रकारः इत्थं तं भूतः प्राप्तः इत्थं भूतः। भूप्राप्तौ इति चौरादिकात् धातोः आधिशाद् वा इति णिजभावे गत्यर्था कर्मक इति सूत्रेण कर्तरि अक्तः प्रत्ययः। लक्षणं ज्ञापकं कंचित् प्रकार विशेषं प्राप्तस्य ज्ञापकवाचकात् तृतीया विभक्तिः भवति इति सूत्रस्य अर्थः। जटाभिस्तापसः इति उदाहरणं। जटा अत्र ज्ञापकं, तापसे तापसत्वम् अत्र प्रकार विशेषः। तदेवात्र ज्ञाप्यं, ज्ञाप्यज्ञापकभावः तृतीयार्थः। यद्यपि जटानां तापसत्वज्ञाने करणत्वादेव तृतीया सिद्धा, तथापि करणत्व अविवक्षायां लक्ष्यलक्षणमात्र विवक्षायां तृतीया विधानार्थम् इदं सूत्रम् इत्यपि अवधेयम्। संज्ञो अन्यतरस्यां कर्मणि संपूर्वस्य जानातेः कर्मणि तृतीया वा स्यात्। पित्रा पितरं वा संजानीते। संपूर्वकस्य ज्ञाधातोः कर्मवाचकात् विकल्पेन तृतीया भवति। पक्षे द्वितीया, यथा पित्रा पितरं वा संजानीते, सम्यक् जानीते इत्यर्थः। सम्प्रतिभ्याम् अनाध्याने इति आत्मनेपदम्। आध्याने तु पित्रा पितरं वा संजानाति। हरदत्तस्तु आध्याने परत्वात् अधिगर्थदेशां कर्मणि इत्यनेन षष्ठीं प्रतिपादयति। किंच अधिगर्थदेशाम् इति षष्ठी शेषष्ठी वर्तते, अतः सा संज्ञोन्नतरस्याम् इत्यस्य परत्वात् बाधिका न भविष्यति इति स्पष्टं प्रतिपादितं श्रीमता भट्टोजीदीक्षितेन वैयाकरणसिद्धान्तकौमुदी व्याख्यायां। सम्प्रति वयं हेतौ इति सूत्रं पठामः। हेतौ हेत्वर्थे तृतीया स्यात्। द्रव्यादिसाधारणं निर्व्यापारसाधारणं च हेतुत्वं। करणत्वं तु क्रियामात्रविषयं व्यापारनियतं च। दण्डेन घटः पुण्येन दृष्टो हरिः। हेतुशब्दः इह लोकप्रसिद्धः कारणपरः, न तु तत्प्रयोजको हेतुश्च इति व्याकरणशास्त्रीयः। तस्य चकारेण कर्तृसंज्ञाविधानात् कर्तृत्वादेव ततः तृतीया सिद्धेः। सम्प्रति इयं जिज्ञासा समुदेति यत् कारणपर्यायः हेतुः ततोपि करणत्वात् तृतीया। किमर्थं हेतौ इति सूत्रम्? इमामेव जिज्ञासां प्रशमयितुं भट्टोजीदीक्षितः आह। द्रव्यादिसाधारणं निर्व्यापारसाधारणं च हेतुत्वं। करणत्वं तु क्रियामात्रविषयं व्यापारनियतं च। दण्डेन घटः पुण्येन दृष्टो हरिः। द्रव्यादि इत्यत्र आदिपदेन गुणक्रिययोः संग्रहः बोध्यः। इत्थं च द्रव्यं गुणं क्रियां वा प्रति यज्जनकं तच्च व्यापारवद् भवतु निर्व्यापारं च भवतु, तत् सर्वत्र हेतुत्वं संभवति। किंच करणत्वं केवलं क्रियाजनके सव्यापारे एव संभवति। इत्थं च द्रव्यजनकः क्रियाजनकः गुणजनकः सव्यापारः निर्व्यापारो वा हेतुः संभवति। किंच करणं तदेव भवति यत् क्रियाजनकं व्यापारवच्च स्यात् इति तात्पर्यं। दण्डेन घटः पुण्येन दृष्टो हरिः इति हेतौ तृतीयायाः उदाहरणम्। अत्र वाक्येन दण्डहेतुको घटः इत्येवार्थः। अत्र दण्डः सव्यापारो वा निर्व्यापारो वा भवतु, दण्डस्य साक्षात् क्रियाजनकत्वाभावात् क्रियान्वयित्वाभावाद् वा तस्य न करणत्वं। हेतुत्वं तु अस्ति। पुण्येन दृष्टो हरिः, अत्र पुण्यं यागादिना स्वर्गफलादिजननीये अवान्तरव्यापाररूपं विवक्षितम्। अत्र पुण्यं हरिदर्शनरूपक्रियायाः जनकं सदपि निर्व्यापारत्वात् न करणं। पुण्येन ब्रह्मवर्चसम् इत्यादि उदाहरणे ब्रह्मवर्चस इति गुणं प्रति पुण्यस्य जनकत्वम्। अत्र
क्रियाजनकत्वाभावात् व्यापारवत्वाभावाच्च पुण्यं न करणम् एवं च अध्ययनेन वसति इत्यादि प्रयोगाः भवन्ति। अध्ययनं तु वासस्य फलं तस्य हेतुत्वं तु नास्ति कथम एतादृशाः प्रयोगाः इति जिज्ञासायाम् उच्यते। फलमपि हेतुः यद्यपि अध्ययनं वासफलं तथापि अध्ययनं मदिष्टसाधनम् इति ज्ञानं वासस्य हेतुः तत्र स्वज्ञानद्वारा अध्ययनम् अपि हेतुः। यदा अध्ययने एतादृशं हेतुत्वं न विवक्ष्यते अध्ययनार्थम् एव वासः इति विवक्ष्यते तदा अध्ययनाय वसति इति प्रयोगः भवत्येव। अलं श्रमेण इत्यत्र कथं तृतीया अत्र हेतुत्वकरणत्वयोः अभावात् इति जिज्ञासायाम् उच्यते। गम्यमानापि क्रिया कारकविभक्तौ प्रयोजिका अलं श्रमेण श्रमेण साध्यं नास्ति इत्यर्थः। हि साधनक्रियां प्रति श्रमः करणम् एवमेव शतेन शतेन वत्सान् पाययति इत्यत्र शतेन शतेन परिच्छिद्य इति क्रिया गम्यते। एतावत् अस्माभिः तृतीया विभक्तिः अधीता। साम्प्रतं वयं चतुर्थी विभक्तिम् अध्येष्यामहे। चतुर्थी विभक्तिरपि कारकचतुर्थी कारकेतरचतुर्थी इति भेदेन द्विधा बोद्धुं शक्यते। कारकचतुर्थी तावत् संप्रदाने चतुर्थी क्रियार्थोपपदस्य अप्रयुज्यमानस्य कर्मणि चतुर्थी मन्यकर्मणि चतुर्थी इत्यादि भेदेन अध्येतुं शक्यते। कारकेतरचतुर्थी तावत् तादर्थे चतुर्थी हितयोगे चतुर्थी नमः स्वस्ति इत्यादि प्रयोगे चतुर्थी इति भेदेन ज्ञातुं शक्यते। वयमत्र संप्रदानातिरिक्तेषु अर्थेषु कुत्र कुत्र चतुर्थी भवति इति यथा सूत्रं पठिष्यामः। पाणिनीयव्याकरणे संप्रदानस्य विविधानि रूपाणि दृश्यन्ते। दानक्रियायाः उद्देश्यं संप्रदानं भवति तथा हि पाणिनीयं सूत्रं कर्मणा यम् अभिप्रैति स संप्रदानम्। दानस्य कर्मणा यम् अभिप्रैति स संप्रदानसंज्ञः स्यात् इति हि सूत्रार्थः। दानस्य कर्मणा कर्मसंज्ञकेन गवादिद्रव्येण यम् उद्देश्यत्वेन अभिप्रैति तत्संप्रदानं भवति इति तात्पर्यम्। इत्थं च देयद्रव्यस्य यत् उद्देश्यं तत्संप्रदानम् इति निष्कर्षः आगच्छति। अत्र संप्रदानसंज्ञा इति महासंज्ञाकरणेन सम्यक् प्रदीयते यस्मै तत्संप्रदानम् इति अन्वर्थबलेन दानम् अत्र स्वस्वत्वनिवृत्तिपूर्वक परस्वत्वोत्पादनरूपम् इति केषाञ्चित् मतं। तन्मते रजकस्य वस्त्रं ददाति इति प्रयोगः भवति न तु रजकाय वस्त्रं ददाति। तत्र दाधातुप्रयोगः लाक्षणिकः। किञ्च भाष्यकारादिमते तु रजकाय वस्त्रं ददाति इत्यपि प्रयोगः साधुः। रजकस्य वस्त्रं ददाति इति प्रयोगस्तु शेषत्वविवक्षायां बोध्यः। सम्प्रति वयं चतुर्थी संप्रदाने इति सूत्रं पठिष्यामः। चतुर्थी संप्रदाने विप्रायगां ददाति। अन्विते संप्रदाने संप्रदानवाचका चतुर्थी विभक्ति भवति। विप्रायगां ददाति इति उदाहरणम्। क्रियया यम् अभिप्रैति सोऽपि संप्रदानं पत्ये शेते क्रियोद्देश्यमपि संप्रदानं भवति। यथा पत्ये शेते पतिम् उद्दिश्य शेते इत्यर्थः। यजेः कर्मणः करणसंज्ञा संप्रदानस्य च कर्मसंज्ञा। पशुना रुद्रं यजते पशुं रुद्रं ददाति इत्यर्थः। यज धातु प्रयोगे एकस्मिन् वाक्ये कर्मणः संप्रदानस्य च समवाये कर्मणः करणसंज्ञा संप्रदानस्य च कर्मसंज्ञा भवति इति बोध्यम्। अत्र यज धातोः अर्थः दानं पशुं रुद्रं ददाति इत्यर्थः। रुच्यर्थानां धातूनां प्रयोगेपि प्रीयमाणस्य संप्रदानसंज्ञा भवति। अत्र पाणिनीयं सूत्रमस्ति रुच्यर्थानां प्रीयमाणः। रुच्यर्थानां धातूनां प्रयोगे प्रीयमाणोऽर्थः संप्रदानं स्यात्। हरये रोचते भक्तिः अन्यकर्तृकोऽभिलाषो रुचिः हरिनिष्ठप्रीतेर्भक्तिः कर्त्री प्रीयमाणः किं देवदत्ताय रोचते मोदकः पथि। रुचदीप्तौ अभिप्रीतौ चेति धातुः। दीप्तिरिः रुच्यर्थेन न विवक्षिता प्रीयमाणः इति विरोधात्। तथा च प्रीतिजननार्थानां धातूनां प्रयोगे प्रीयमाणः अर्थः संप्रदानसंज्ञः भवति। हरये रोचते भक्तिः इति उदाहरणम्। भक्तिः स्वविषयां प्रीतिं हरौ जनयति। अत्र हरेः कर्मसंज्ञा प्राप्ता। भक्तिगतव्यापारप्रयोज्य प्रीतिरूपफलस्य आश्रयत्वात् तां प्रबाध्य अनेन संप्रदानसंज्ञा विधीयते। हरिः भक्तिम् अभिलषति इत्यत्र हरेः संप्रदानसंज्ञा किमर्थं न भवति इति जिज्ञासायामुच्यते अन्यकर्तृकोऽभिलाषो रुचिः। अयं भावः रुचधात्वर्थः तावत् समवायेन प्रीत्याश्रयापेक्षया यत् अन्यत् तत्कर्तृकाभिलाषः।
प्रीत्याश्रयकर्तृकः किञ्चिद्विषयकः इच्छाविशेषः अभिलाषः तथा च रुच्यर्थत्वाभावात् अभिलषतेः योगे न संप्रदानसंज्ञा। हरये रोचते भक्तिः इत्यत्र प्रीत्याश्रयः हरिः तदपेक्षया यत् अन्यत् भक्तिः तत्कर्तृकैव प्रीतिः। हरेरेव समवायसम्बन्धेन प्रीत्याश्रयत्वात् प्रीयमाणत्वात् भक्तेः प्रीयमाणत्वाभावात् न तस्याः संप्रदानत्वम् इति धिया उक्तं हरिनिष्ठप्रीतेः भक्तिः कर्त्री। सम्प्रति वयं श्लाघभ्नुस्थाशपां गीप्स्यमानः इति सूत्रं पठामः। येषां प्रयोगे बोधयितुम् इष्टः संप्रदानं स्यात्। गोपी स्मरात् कृष्णाय श्लाघते हनुते तिष्ठते शपते वा। गीप्स्यमानः किं देवदत्ताय श्लाघते पथि। श्लाघकथने हनुम् अपनयने ष्ठागतिनिवृत्तौ शप उपालम्भे एतेषां धातूनां प्रयोगे बोधयितुम् इष्यमाणः संप्रदानसंज्ञः स्यात् इति सूत्रार्थः। अत्र श्लाघादीनां स्तुत्यादिना बोधनम् अर्थः। गोपी स्मरात् कृष्णाय श्लाघते मन्मथपीडावशात् गोपी आत्मस्तुत्या विरहवेदनां कृष्णं बोधयति। कृष्णस्यैव स्तुत्यत्वे तु द्वितीया भवति। धारेरुत्तमर्णः धारयतेः प्रयोगे उत्तमर्णः उक्तसंज्ञः स्यात्। भक्ताय धारयति मोक्षं हरिः। उत्तमर्णः किं देवदत्ताय शतं धारयति ग्रामे। नियतकाले अर्पणबुद्ध्या स्वीकृतं द्रव्यं ऋणम्। ऋणस्य गृहीता अधवर्णः तस्य अर्पयिता उत्तमर्णः। धारयतेः प्रयोगे उत्तमर्णस्य भक्तस्य संप्रदानत्वं तेन भक्ताय धारयति मोक्षं हरिः इति प्रयोगः सम्पद्यते। भक्तः हरये भक्त्या यां कामपि भावनां प्रयच्छति तस्याः स्वीकरणात् हरिः अधवर्णः भक्तः उत्तमर्णः। इदानीं वयम् अन्यानि अवशिष्टानि संप्रदानसंज्ञाविधायकानि सूत्राणि अतीव संक्षेपेण पठामः। यथा स्पृहेरीप्सितः स्पृहयतेः प्रयोगे इष्टः संप्रदानं स्यात्। पुष्पेभ्यः स्पृह्यति। प्रकर्षविवक्षायां परत्वात् कर्मसंज्ञा एव भवति। यथा पुष्पाणि स्पृह्यति। एवमेव क्रुद्धदुहेर्ष्यासूयार्थानां यं प्रतिकोपः इत्यपि संप्रदानसंज्ञाविधायकं सूत्रं वर्तते। अत्र क्रुद्ध द्रुह ईर्ष्य असूय इत्येतेषां धातूनां तत्पर्यायाणां च प्रयोगे यं प्रतिकोपः सः संप्रदानसंज्ञकः भवति इति सूत्रार्थः सम्पद्यते। हरये क्रुध्यति हरये द्रुह्यति हरये ईर्ष्यति हरये असूयति इत्यादि उदाहरणानि। क्रोधः अमर्षः द्रोहः अपकारः ईर्ष्या अक्षमा असूया गुणेषु दोषाविष्करणं। क्रुद्रुहोरुसृष्टयोः कर्म सोपसर्गयोः अनयोः यं प्रतिकोपः तत्कारकं कर्मसंज्ञं स्यात्। यथा क्रूरम् अभिक्रुध्यति क्रूरम् अभिद्रुह्यति। राध ईक्ष धातोः प्रयोगे अपि यस्य कृते विप्रश्नः सोऽपि संप्रदानं भवति। यथा कृष्णाय राध्यति कृष्णाय ईक्षते वा। अत्र सूत्रं वर्तते राधीक्ष्योर्यस्य विप्रश्नः प्रतिपूर्वस्य आङ्पूर्वस्य च श्वः योगे प्रवर्तनारूपस्य पूर्वव्यापारस्य कर्ता संप्रदानं भवति। यथा विप्राय गां प्रतिशृणोति आशृणोति वा। अत्र सूत्रं वर्तते प्रत्याङ्भ्यां श्रुवः पूर्वस्य कर्ता। एवमेव प्रतिपूर्वस्य आङ्पूर्वस्य च गृणातेः पूर्वव्यापारस्य कर्तृकारकं संप्रदानं भवति। यथा होत्रे अनुगृणाति प्रतिगृणाति। सूत्रं वर्तते परिक्रयणे संप्रदानम् अन्यतरस्यां। परिक्रयणार्थे साधकतमं कारकं विकल्पेन संप्रदानसंज्ञकं भवति इति तदर्थः। यथा शतेन शताय वा परिक्रीतः। परिमितकालं भृत्या स्वीकरणं परिक्रयणं। तुभ्यम् एतावत् वेतनं दीयते तद्गृह्णन् एतावन्तं कालं त्वं मम कर्म करो भव इत्येवं परिमितकालं भृत्या स्वीकरणं परिक्रयणम् उच्यते। वयं संप्रदानकारकस्य पाणिनीयसूत्राणि अत्यधिकं संक्षेपेण अधीतवन्तः। संप्रदानातिरिक्तेषु कारकेषु कारकातिरिक्तेषु अर्थेषु च चतुर्थी विभक्तिः कुत्र भवति इत्यपि संक्षेपेण ज्ञास्यामः। यथा तादर्थे चतुर्थी वाच्या इति वार्तिकेन तादर्थे चतुर्थी विधीयते। मुक्तये हरिं भजति इति उदाहरणं। तस्मै इदं तदर्थं तदर्थस्य भावः तादर्थ्यम्। एवमेव कृपि सम्पद्यमाने च इति वार्तिकेन कृपि धातौ तत्पर्याये वा प्रयुज्यमाने सति सम्पद्यमाने अर्थे वर्तमानात् चतुर्थी विभक्तिः विधीयते। भक्तिः ज्ञानाय कल्पते सम्पद्यते जायते इति उदाहरणम्।
उत्पातेन ज्ञापिते च इति वार्तिकेन शुभाशुभसूचक आकस्मिक भूतविकार रूपेण उत्पातेन सूचिते अर्थे विद्यमानात् शब्दा चतुर्थी विभक्ति भवति। यथा वाताय कपिला विद्युत् आतपायाति लोहिनी पीता वर्षाय विज्ञेया दुर्भिक्षाय सिता भवेत्। एवमेव हितयोगे च इति वार्तिकेन हितशब्दप्रयोगे चतुर्थी भवति। यथा ब्राह्मणाय हितम् अपि च क्रियार्थोपपदस्य च कर्मणि स्थानिनः इति सूत्रेण अप्रयुज्यमानस्य तुमुन्नन्तस्य कर्मणि चतुर्थी भवति। यथा फलेभ्यो याति फलानि आहर्तुं याति इत्यर्थः। तुमर्थाच्च भाववचनात् इति सूत्रेण भाववचनाश्च इति सूत्रेण यो विहितः तदन्ता चतुर्थी विधीयते। यथा यागाय याति यष्टुं याति इत्यर्थः। अत्र यागः इत्यत्र घञ् प्रत्ययः तुमुन् अर्थे एव वर्तते। अतः याग इति शब्दः एव यागाय इत्यस्य अभिधायकः। तथापि एतेन सूत्रेण अत्र चतुर्थी विधीयते तथा प्रयोगदर्शनात्। एवमेव नमः स्वस्ति स्वाहा सुधा अलङ् वषट् योगाच्च इति सूत्रेण एतेषां योगे चतुर्थी विधीयते। हरये नमः प्रजाभ्यः स्वस्ति अग्नये स्वाहा पितृभ्यः सुधा इत्यादीनि उदाहरणानि। उपपदविभक्तेः कारकविभक्तिर्बलीयसी इति परिभाषया नमस्करोति देवान् इत्यत्र कर्मणि द्वितीया एव भवति। अलमिति पर्याप्त्यर्थकस्य बोधकं वर्तते। अतः दैत्येभ्यो हरिरलं प्रभुः समर्थः शक्तः इत्यादीनि उदाहरणानि भवन्ति। मन्यकर्मणि अनादरे विभाषा अप्राणिषु इति सूत्रेण प्राणिवर्जे मन्यतेः कर्मणि चतुर्थी विकल्पेन विधीयते। तिरस्कारे गम्यमाने न त्वां तृणं मन्ये तृणाय वा इति उदाहरणं। शिना निर्देशात् दिवादिगणीय मन धातु प्रयोगे एव चतुर्थी भवति। तनादिगणीय मन धातु प्रयोगे न भवति। अतः न त्वां तृणं मन्ये इत्यत्र चतुर्थी न। अत्र एकं वार्तिकम् अपि वर्तते। अप्राणिषु इति अपनीय नौ काक अन्न शुक शृगाल वर्जेष्विति वाच्यं। तेन न त्वां नावम् अन्नं वा मन्ये इत्यत्र अप्राणित्वेपि चतुर्थी न त्वां शुने मन्ये इत्यत्र प्राणित्वेपि भवति। गत्यर्थकर्मणि द्वितीया चतुर्थ्यौ चेष्टायाम् अनुध्वनित सूत्रेण अध्वभिन्ने गत्यर्थानां कर्मणि द्वितीया चतुर्थी च विधीयेते। शारीरिकक्रियायां सत्यां ग्रामं ग्रामाय वा गच्छति इति उदाहरणं। शारीरिकचेष्टायाः अभावे मनसा हरिं व्रजति इत्यत्र चतुर्थी न भवति। अनध्वनि इति निषेधेन पन्थानं गच्छति इत्यत्र चतुर्थी न भवति। किंच गन्त्रा अधिष्ठिते अध्वनि एव अयं निषेधः। अतः यदा तु उत्पथात् पन्था एव आक्रमितुम् इष्यते तदा चतुर्थी भवत्येव। यथा उत्पथेन पथे गच्छति। इदानीम् अस्माभिः चतुर्थ्याः संक्षेपः अधीतः। अद्य अस्माभिः तृतीया विभक्तिः चतुर्थी विभक्तिश्च अधीता। तृतीया विभक्तौ अस्माभिः कर्तुः स्वरूपं करणस्य स्वरूपं ज्ञातम्। कर्तृसंज्ञा विधायकं सूत्रं स्वतन्त्रः कर्ता इत्यपि अस्माभिः अधीतम्। अपि च अस्माभिः एतत् ज्ञातं यद् व्याकरणशास्त्रे विवक्षाधीना कारकव्यवस्था भवति। अपि च अस्माभिः साधकतमं करणम् इति सूत्रेण करणसंज्ञायाः विषये विस्तरेण अध्ययनं विहितं। तृतीया विभक्तौ अस्माभिः कर्तुः स्वरूपं करणस्य स्वरूपं कर्तृकरणयोः तृतीया विधानं च ज्ञातम्। अपि च दिवः कर्म च इति सूत्रेण करणसंज्ञा कर्मसंज्ञायाः कुत्र समावेशः भवति तस्य च किं फलं भवति इत्यपि अस्माभिः ज्ञातं। तथा च हेतौ इति सूत्रे हेतुकरणयोः मध्ये कः भेदः इत्यपि विषयः अस्माभिः विचारितः। चतुर्थी विभक्तौ अस्माभिः संप्रदानस्य स्वरूपं ज्ञातम्। अपि च संप्रदानसंज्ञाविधायकानि नैकानि सूत्राणि अस्माभिः अधीतानि। भवद्भ्यः सर्वेभ्यः शुभकामनाः। धन्यवादाः। नमस्काराः।